छात्राः स्वागतम्। दशम्याः कक्षायाः एषा कक्षा वर्तते। अद्य अहं पाठस्य समाप्तेः अनन्तरम् अभ्यासस्य अन्तिमघट्टम् अस्माभिः किं करणीयम् इति वदामि। प्रथमम् अस्माभिः दशमकक्षायाः शेमुषी पाठ्यपुस्तकं पठितं। तत्र सुभाषितानि सर्वाणि एवम् आलस्यं हि मनुष्याणाम् इति स्वीकृत्य विचित्रे खलु संसारे इत्यत्र पर्यन्तं 10 सुभाषितानि पठितानि। एवं 10 सुभाषितानाम् अन्वयः अस्माभिः पठितः आसीत्। अन्वयः सम्यक् पठितः। प्रत्येकस्यापि अनुनयः अन्वयः भवति। अन्वयेन श्लोकस्य अर्थः सम्यक् ज्ञायते। तदनन्तरं प्रश्नानाम् उत्तराणि संस्कृतभाषया लिखता इत्यस्यापि अभ्यासः सम्पादितः। अत्र 6 प्रश्नाः आसन्। 6 प्रश्नानाम् उत्तरं सम्पादितम्। अनन्तरम् अन्वयं पूरयता इत्यत्र सुभाषितद्वयस्य अन्वयः अपि पूरितः पुनः। तदनन्तरम् अधोलिखितानां पदानां विलोमपदानि पाठात् चित्वा लिखता इति आसीत्। पाठात् चित्वा अस्माभिः विलोमपदानि लिखितानि आसन्। अत्रापि कति 7 पदानि आसन्। 7 पदानाम् अस्माभिः विलोमपदानि सम्पादितानि। तदनन्तरम् अधोलिखितानां वाक्यानां कृते समानार्थकान् श्लोकांशान् पाठात् चित्वा लिखत इत्यस्य प्रथमं वाक्यम् अवगत्य तदनन्तरं तत्समान अर्थबोधकानि सुभाषितानां पादानि स्वीकृत्य अस्माभिः अत्र लिखितानि। तदनन्तरं यथा निर्देशं बहुवचने कर्मवाच्ये अस्माभिः लिखितम् आसीत्। ततः परम् अस्माभिः सन्धिः सन्धिच्छेदः च सम्पादितः। अत्र 7 पदानि आसन्। ततः अस्माभिः संस्कृतेन वाक्यप्रयोगं कुरुताम् इति अभ्यासः कृतः। एषः अभ्यासः अतीव मुख्यः आसीत्। यतः अस्माभिः रचनात्मककार्ये चित्रवर्णने भवद्भिः किं करणीयं भवति, चित्रं दृष्ट्वा शुद्धवाक्यानि रचनीयानि भवन्ति। कदाचित् यदि चित्रं स्पष्टं न भवेत् तदानीं तत्र दत्तानां मञ्जूषायां दत्तानां शब्दानां सहायतया अपि भवद्भिः शुद्धानि वाक्यानि लिखितुं शक्यन्ते। तदर्थं भवतां कृते सहायतार्थम् एषः अभ्यासः आसीत्। यत्र पदानि स्वीकृत्य भवन्तः स्वयं शुद्धानि वाक्यानि लिखितवन्तः। तदनन्तरं वर्तते परियोजनाकार्यं। परियोजनाकार्ये उद्यमस्य माहात्म्यम् अधिकृत्य 5 श्लोकाः सङ्गृहीताः अथवा कापि कथा यत्र भवताभिः पठिता आसीत्, यत्र उद्यमस्य वर्णनं कृतं तस्य सारांशः अपि भवद्भिः लिखितः आसीत्। निमित्तमुद्दिश्य यः प्रकुप्यति, अर्थात् भवतां कोपस्य कारणं किमासीत् अथवा अन्येषां कोपस्य कारणं भवन्तः यथा अभवन् इत्यादिकम् अपि अस्माभिः सम्पादितम् आसीत्। ततः परम् अस्माभिः इदानीं योग्यताविस्तारे एतदस्ति योग्यताविस्तारः। योग्यताविस्तारे भवद्भिः ज्ञातव्यः अस्ति यथा तत्पुरुषसमासः कथं भवति इति। तत्पुरुषः समासः अत्र शरीरस्थः इति अस्ति। शरीरे स्थितः शरीरस्थः इति भवति। गृहे स्थितः गृहस्थः। मनसि स्थितः मनस्थः। अर्थात् अत्र सर्वत्र पश्यन्तु। एकवारं पठामि। शरीरे स्थितः शरीरस्थः। गृहे स्थितः गृहस्थः। मनसि स्थितः मनस्थः। तटे स्थितः तटस्थः। कूपे स्थितः कूपस्थः। वृक्षे स्थितः वृक्षस्थः। विमाने स्थितः विमानस्थः इति भवति। अत्र सर्वत्र शरीरे गृहे मनसि तटे कूपे वृक्षे विमाने अत्र सर्वत्र किमस्ति
समानता पश्यन्तु चिन्तयन्तु समानं नाम अत्र सर्वत्र सप्तमी विभक्तिः अस्ति का विभक्तिरस्ति सप्तमी विभक्तिः अस्ति अर्थात् एषा अस्ति सप्तमी तत्पुरुषसमासः एवं भवद्भिः ज्ञातुं शक्यते उपपद तत्पुरुषरूपेणापि भवद्भिः ज्ञातुं शक्यते शरीरे तिष्ठति इति शरीरस्थः गृहे तिष्ठति इति गृहस्थः मनसि तिष्ठति इति मनस्थः तटे तिष्ठति इति तटस्थः तत् किं भवति उपपद तत्पुरुषसमासः भवति अग्रे अविभवसमासस्यापि उदाहरणानि अस्माभिः दृष्टानि सन्ति निर्गुणं गुणस्य अभावः अथवा गुणानाम् अभावः निर्मक्षिकं मक्षिकाणाम् अभावः अत्र मक्षिकाणाम् अभावः इत्यत्र ण यतः श वर्तते इत्यस्मात् ण आगतं निर्बलं बलस्य अभावः निर्बलं जलस्य अभावः निर्जलं निराहारम् आहारस्य अभावः हारस्य अभावः न भवति निराहारं निर् अधिकम् आहारं निराहारं निर् इति उपसर्गः आहार इति शब्दः वर्तते निराहारः निर्भयं भयस्य अभावः निर्भयम् अनन्तरं पर्यायवाचिनि पदानि अपि अस्माभिः पठितानि आसन् यथा शत्रुः इत्यस्य पर्यायः रिपुः अरिः वैरिः शत्रुः नाम रिपुः अरिः वैरिः एनिमि मित्रं सखा बन्धुः सुहृत् this is very important because in letter writing also when you write to the friend you should know what are all the synonyms pre padani mitram ityasya many times they will give bhavatah abhinnam suhrit suhrit is used most of the time in the letters that's why my dear boys you must know this suhrit is very important at the same time vanhihi nama agnihi fire vanhihi agnihi dahakaha pavakaha analaha anilaha means air analaha means fire you must know this very well sudhiyaha vidvamsaha विघ्नाः अभिघ्नाः पंडिताः कोविदः बुधः these are all the synonyms for sudhihi अश्वः अश्वः तुरगः हयः घोटकः अश्वः तुरगः हयः घोटकः means horse you should know very well गजः गजः elephant करी करी हस्ती दन्ती नागः नागः इत्यस्य अर्थः गजः इत्यपि भवति वृक्षः वृक्षः द्रुमः तरुः महीरुहः मह्याः आरुह्यते इति महीरुहः महीरुहः नाम वृक्षः महीधरः नाम पर्वतः महीपालः नाम राजा महीपतिः नाम अपि राजा भवति मही मही नाम भूमिः भूरुहः इत्यपि भवन्तः वक्तुं शक्नुवन्ति भूरुहः महीरुहः इत्यादिकं भवन्तः स्वयं वक्तुं शक्नुवन्ति सविता दिस इज very important being in the class 10th you must know that savita is not akaranta strilinga savita is a rukaranta pullinga shabdah you might have
heard some girls keeping the name Savita, but Savita is mistakenly kept. Savita is a pullinga shabda in Sanskrit. Savita means rukaranta pullinga shabda yata pita. Pita, pitarau, pitaraha, you know, like that. Savita, savitarau, savitaraha iti bhavati. Savita nama suryaha. Mitraha, this is also very important. Mitram, if it comes in Napumsakalinga, the meaning will be friend. If the same comes in Mitraha, Mitraha means sun. See how much difference is there? Divakaraha, Bhaskaraha, Dinakaraha, Divaseshwaraha. These are all the words used for sun. So like this, in this lesson you will find many things. So for that, knowing the Paryaya Padani and Viloma Padani is very, very important. One more good news I would like to share with you all. The CBSE has reduced all your syllabus. At present, we will be having only 7 lessons. So, the other lessons which we have learnt, many lessons are eliminated. Don't worry, we have learnt that knowledge nobody can eliminate, but your syllabus is only 7 lessons. And as we had earlier 4 sections. Section A, Apatita Avbodhanam. Section B, Rachanatmakam Karyam. Section C, Anuprayuktam Vyakaranam. Section D, Patita Avbodhanam was there. So instead of 4, now CBSE has made only 2 sections. Understood? But nothing to worry, nothing has gone. Instead of 4, they made the 2 sections only. Section A and B is together becoming 1 section, and C and D is becoming B section. That's all. Nothing changes there. Not to get fear, don't get confused. So you have to write what you are writing, is it? But the syllabus is very less. We have already covered more than half of the syllabus. That means we have covered 4 lessons. Remaining 3 lessons we will cover in the coming days. So henceforth we will be going little slow, and we can have 2 to 3 rounds of revision also very well. So that's why study slowly but study thoroughly. That is very, very important. Bhavatu Shubhadinam, Bhavatu Anudinam. Dhanyavadaha.